श्रीकृष्णाय परब्रह्मणे नमः. श्रीमन्नारायणीयं दशकं 86. साल्वो भैष्मी विवाहे यदुबलविजितः चन्द्रचूडाद्विमानं विन्दन् सौभं समायी त्वयि वसति कुरूं त्वत्पुरीमभ्यभाक्षीत्. प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तम्. तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धा स च किल गदया शार्ङ्गमभ्रंशयत्ते. माया तातं व्यहिंसीत् अपि तव पुरस्तत्त्वयापि क्षणार्धं नाज्ञायीत्याहुरेके तदिदमवमतं व्यास एव ज्ञषेधीत्. क्षिप्त्वा सौभं गदा चूर्णितमुदकनिधौ मङ्क्षुसाल्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्चद्गदां ते. कौमोदक्या हतोऽसावपि सुकृतिनिधिश्चैद्यवत्प्रापदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः. त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके सन्यतायाः क्रन्दन्त्या याज्ञसेन्या सकरुणमकृताश्चेलमालामनन्ताम्. अण्णान्तप्राप्तशर्वांशज मुनिचकितद्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृतास्तृप्तिमन्तं वनान्ते. युद्धोद्योगेऽथ मन्त्रे मिलति सति वृतः फल्गुणेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत्पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेन व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः. जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा. को वध्यः कोऽत्र हन्ता तदिह वधभियं प्रोज्यमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम्. भक्तो तं सेथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दति अयुतसमधिकं प्राप्तसादे च पार्थे. निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदादपागाः. युद्धे द्रोणस्य हस्ती स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्तचक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजम्. नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्. युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थायि सूत क्षयकृदतसुतं तत्पदे कल्पयित्वा. यज्ञज्ञं वल्कलं पर्वणि परिदलयन्। स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधन रणमशमं वीक्ष्य यातः पुरीं ते। संसुप्तद्रौपदेय क्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे। उच्छित्यै पाण्डवानां पुनरपि च विशत्युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमकाश्चक्रपाणिर्विभो त्वम्। धर्मौघं धर्मसूनोरभिदददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयम्। संयाज्याताश्वमेधैः त्रिभिरतिमहितैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। श्रीकृष्णाय परब्रह्मणे नमः।